आप्यायमानो अमृताय विश्वा सद्यो चातं प्रपद्यामि सद्यो चाताय वै नमो नमः भवे भवेनाति भवे भव स्वमां भवोद्भवाय नमः अविन्नो कालयष्णोरस्वस्य भाजिनः सुरभिनो आददिक्रा सबसा पंचकृष्टे सूर्ययवज्योतिदापस्तसाना सहस्रा शरदा वाजर्वा प्रणक्तुमत्तमिदगंसि मदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्वनाय नमः क्रमसि ज्योतिरसि तेजोसि देवो पुनः पच्चित्रेण पवित्रेण पशो सूर्यस्य रश्मिः कृतं मिक्षे गतमस्तयोनिर्गतेशितो गुदुमस्य दाम अनुष्वतमावगमादयस्व स्वाहा कृतं विषवः शिखव्याम् कोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मधुमाकारुदायते मधुक्षरन्दिन्दवः मार्गेण सन्दोषदेः मधुनक्कमुदोषदे मधुमत्पातिरगुम्रजः मधुत्यौरस्तु नः पिता मधुमान्नो वनस्पते मधुमागमस्तदोर्यः मार्दीर्घावो भवन्तु नः यन्मदनो मदव्यं परमन्ना वीर्यः तेनाहं मदनो मदव्येन परमेणान्नाद्येन वीर्येण परमो नादो मदभ्योऽसानि पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नमः शिवाय शर्करासुदर्वा अग्निर्तच्चन्द्रं हिरण्यम् अभ्यस्सम्भूतमृतं प्रजासु यत्संवरनुत्तरदो निधाय अधिप्रयच्छन्दुरितन्तरेयम् स्वादुपवस दिव्याय जन्मने स्वादुरुद्राय सुभवे सुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमादाभ्यः सर्वविद्यानामेश्वर सर्वभूतानां ब्रह्माधिपते ब्रह्मणो ब्रह्मा शिवो मे अस्तु सदाशिवो फलनेर्या अपला पुष्पायाश्च पुष्पणे बृहस्पते प्रसूतास्तानो मुञ्चत्तगुं वसः
पैतमृत्युपरन्नागन्वैव स्वतो नोऽपयं गृणोतु अर्णं विनश्येतां सचीपतिः परं मृत्योऽनुपरीयपन्तां यस्य स्वैतरो देवयानात् प्रजागम्रीरिषोमोत वीरान् मातं प्राणं मनसान्वारवामहे प्रजापति यौवनस्य गोप्ताः स नो मृत्योस्तायतां वामसंवसोजो जीवा जरामशीमहे अमूर्तभूयाय समस्त बृहस्पति अभिशस्ते रमञ्चः प्रत्यो अनामस्पिनामत्वमस्मात् देवानामग्नेभिषजा सजीभिः हरिकम् अनन्तमुनयन्ति देवा विश्वस्येषाणं वृषभं मतीनाम् ब्रह्मस्वरूपानुमेकादयनं मामिवधेर्विक्रमस्व शक्लैदग्निगं दानमुभौ लोकोऽसनेमहं वयो लोकयोर्मृत्वात् तराम्यहं माचिदो मृत्यो मावधेर्मामे बलं भृगो मा प्रमोषेः प्रजां मामेरिषायुरुक्त्वा अभिशाविधेम मानो मान्तमुतमानो अर्भकं मानमुक्षन्तमुतमानमुक्षितम् नो वदे पितरं मोत मातरं प्रियामानस्तनोरुदरीरिषा मानस्तोके तनये मानायुषिमानो गोषमानो अश्वेशरीरिषा वीरान् मानो रुद्रमामिदो वेरवेश्वन्तो नमदा विदेमते पतेन त्वतेदान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्तेजोमस्तन्नो अस्तु वैकुस्यामतयोरीणाम् विषेन्द्र पुरयेतु न स्वस्तिदा अभयङ्करः त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकं वन्दनां मृत्योर्मुक्षीयमामृतात् मृत्युभक्षुदम् अभेदसदङ्कृति अगानो अग्नावः रायस्पोषकं सहस्रम् एते सकस्समयतं पाशाः मृत्योर्मत्याय हन्तवे तान्यज्ञस्य माया सर्वान् वेजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा उर्भुवस्सुवः ओजोपलं ब्रह्मक्षत्रं यशो महत् सत्यन्तपो नाम रूपममृतं चक्षुश्रोत्रं मनायो विश्वं विसोमः समन्तगोभरोभाः जातवेदा यदि बाबावकोसे वैश्वानरो यदि वा वैदुतोऽसि तं प्रजाभ्यो यजमानाय लोकम् ओजम्बोक्षेन् ददद्यावृत्स्व प्रातरिन्द्रगम् अवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्वकं भूषणं ब्रह्मणस्पतिं प्रातः सोममुत उद्रं वेम प्रातर्जिदं भगमुग्रहुं विवेम वयं पुत्रमदितेर्यो विदर्ता आद्रच्छिद्यं मन्यमानस्तुरच्छित्रा च चित्यं भगं भक्षेत्याह भगप्रणेतर्भगसत्यराधो भगेमां धियमुद वददन्नः भगप्रणो जनेदो विरश्वैर्भगप्रणिन्वन्तस्याम मुतेतानिर्भगवन्तस्यामोदपवित्रमूर्मध्यन्नाम् उदोदितामगन् सूर्यस्य देवानागं सुतावस्याम एवमस्तु देवास्तेन वयं भगवन्तस्याम तन्त्वा भग सर्वैतो योषसो न मन्ददधिक्रावे वसुचये पदाय अर्वाचीरं वसुविदं वसन्नो रथमिव वाजिनावअन्तो अश्वावतीर्गोमतेर्न उषासो वीरमते शतमुच्छन्तु भद्रा गृहन्तु आना विश्वदप्रवीणा यूयं पादस्वस्तिभिः सदा नः यो माग्ने भागिनगं शन्तमता भागं जिगीर्षति भागिनं कुरु भाग्यदेवतायै नमः
आदर्श नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगं सर्वभूतानां तामिकोपक्वये श्रियम् उपास्मैतायनपमानायेन्दवे अविदेवान्यक्षसे आयने ते पतयने दूर्वारो अन्धुपुष्पिणीः गृहाश्च पुण्डलीकानि समुद्रस्य गृहा इमे तत्सुवर्णगं हिरण्यभवत् तत्सुवर्णस्य हिरण्यस्य जन्म भगं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना वदे तच्चयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् वस्तुतिपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः शास्तेयं यजमानोऽसो आयुराशास्ते शुप्रतश्वमाशास्ते सदासनश्यामाशास्ते उत्तरान् देवयज्ञामाशास्ते भूयो अविश्वरमाशास्ते दिव्यङ्गामाशास्ते विश्वं प्रियमाशास्ते यजनेन विशाशास्ते तदस्यात् तदस्मै देवाना सन्तां
तदग्निर्देवो देवेभ्यो मनत वयमग्निर्माणुषाः निर्माणुषाः इष्टं च वेतं च उभे च नोद्यावा पृथिवे वसस्पाताम् ऋतिर्वामस्येतं च नमो देवेभ्यः शंच मे मयच्च मे प्रियंच मे नु कामच्च मे सौमनदस्य भद्रंच मे श्रेयश्च मे अस्यच्च मे यसच्च मे भगच्च मे दमनं च मे अन्ताच्च मे दत्त क्षेमच्च मे युधश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातं च मे सोच्च मे प्रदोच्च मे सेरञ्च लयश्च मृतं च मे यक्ष्मञ्च मे नामश्च जीवातश्च मे दीर्घायुत्तं च मे नमित्तं च मे वञ्च सुखं च मे शयनं च मे सोषा च मे सुदिनं च मे देवहर्मणो मदानि विश्वे सोक्तवाच पृथिवी मातर्मायुगं श्रीर्मधुमनुष्ये मधुजनिष्ये मधुवक्ष्यामि वदिष्यामि मधुमदीन् देवेभ्यो वाचमुद्याजगं शोषेण्या मनुष्य व्यत्तम्मा देवा वन्तु शोभायै पितरो नु मदन्तो ॐ शान्ति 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 शम्भवे नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवौतोत इषवे नमः नमस्ते अस्तु तन्मने बाहुभ्यामुत ते नमः याते शिवतमा शिवं बभूवते दलः सर्व्या यातवतया नो रुद्रमणया याते रुद्र शिवा तनोरघोरा पापकाशिनी नस्तनुवासन्तमया गिरिशन्तापिताकशे यामयाङ्गिरहन्तहस्ते वस्तस्तवे शिवाङ्गिरितदां कुर्मायुगं से पुरुषं जगत् शिवेन वददात्वागिरेशाच्च वदामसे यथा न सर्वमिज्जगति यस्मगं सुमनासत् अद्य वोचति वक्ता प्रथमो देव्योऽभिषक् अयं सर्वान् जम्बयन् सर्वाच यातु धान्या अदो व्यस्ताम्रो अरुणोत बब्लुस्तु मङ्गला क्षेमागं रुद्राभितो वित्तुस्सगस्सो वैशाखुम्येडयिमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उदयनं गोपादशन्नदशन्नदार्यः तैनां विश्वाभूतानुदृष्टोमलयातुरः नमस्तलेलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्वसत्त्वानो गन्धेभ्यो गरन्नमः प्रमुञ्चतन्मनस्तमुपयोरात्रियोज्जा यास्तदेहस्तैष वप्पराता भगवो वपा अपतत्यतनुस्त्वगं सहस्रशदे सुदे निशीर्यशल्यानामुखा शिवो नः सुमना भव विज्यन्तनुकपर्दिनो विशल्यो बाणभागमुता अनेशन्नस्येष वाभुरस्य निषङ्गति याते हेतुर्मेरुष्टमहस्ते बभूव ते तनूतयास्मान् विश्वदस्मयक्ष्मया परिभुजा
नमस्ते अस्वायुधाय अनाथताय तिष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो येतिरस्मान् भुनक्तु विश्वतः अदोदितिष्ठभारे अस्मिन्निधे इदं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यभागवे सेनान्ये पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय त्रिशीमदेवतीनां पदये नमो नमो बब्लसाय विव्याधिनेन्नानां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो भवस्येत्यै जगतां पदये नमो नमो रुद्राय गताभिने क्षेत्राणां पदये नमो नमः सूताय हुन्द्याय वनानां पदये नमो नमो रोगिताय सपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिज क्षाणां पदये नमो नमो भुवन्दये वारिवस्कृतायोषधीनां पदये नमो नमो उच्चैर्घोषाय ग्रन्थयते पत्तीनां पदये नमो नमः कृष्णवीताय दावदे सत्त्वनां पदये नमः नमः सकमानाय निव्याधिनाव्याधिनीनां पदये नमो नमः खगुपाय निशङ्गिने तेनानां पदये नमो नमो निशङ्किन इषितिमते तस्कराणां पदये नमो नमो वञ्चते परिवञ्चते सायूनां पदये नमो नमो निचेरवे परिजरायारण्यानां पदये नमो नमः शिखागं सद्भ्यो मुष्यतां पदये नमो नमो सिमद्भ्यो नक्तञ्जरत्य प्रगन्धानां पदये नमो नमो उष्णीशिने गिरिजराजकुलुञ्चानां पदये नमो नमः इषुमद्भ्यो दन्भाविभ्यश्च नम आतन्वानेभ्य प्रतिददानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमो चद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमो गुणाभ्यस्त्रिगम्मदेभ्यश्च वो नमो घृतेभ्यो घृतपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः चुल्लकेभ्यश्च वो नमो रतिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः क्षत्रुभ्यः सङ्ग्रहीतुभ्यश्च वो नमो तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जशेभ्यो निषादेभ्यश्च वो नमः ईशकृभ्यो धन्वकृभ्यश्च वो नमो मृगजिभ्यः स्वनिभ्यश्च वो नमो स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पतुपतये च नमो नीलग्रीवाय दिगण्टाय च नमः गवर्धिने च दिप्तकेशाय च नमः सहस्राक्षाय च सतधन्वने च नमो गिरिविष्टाय च नमो मेरुष्टमाय च सुमते च नमो कृष्णाय च वामनाय च नमो बृहते च वर्षीयते च नमो रुद्राय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च आचवेजाजिराय च नमः शीघ्रियाय दशेभ्याय नमः ऊर्ध्याय च वत्सल्याय च नमः स्रोतस्याय च द्विभ्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च परजाय नमो मध्यमाय च भगल्भाय च नमो च कन्याय च बुद्ध्याय च नमः सोऽध्याय च प्रतिसंध्याय च नमो याम्याय च क्षेम्याय च नमो वर्ध्याय च कल्याय च नमः सोऽध्याय च वसान्याय च नमो वन्याय च कक्षाय नमः श्रवाय च प्रतिश्रवाय च नमः आशु सासुरदाय च नमः शूराय दावविन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च
नमो दुन्दुभ्याय चाखनन्याय नमो विश्ववेद प्रमुजाय नमो दूताय दप्रहिताय नमो निशङ्गिने तेषतिमते च नमः तीक्ष्णेश युतिने च नमः स्वायुताय सुधन्वने च नमः सुद्याय च पद्याय च नमः काट्याय च नीप्याय च नमः सूद्याय तरस्याय नमो नाद्याय च वैशन्ताय च नमः कूप्याय च चावट्याय च नमो वक्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः द्रियाय च दव्याय च नमो वाद्याय च रेश्मे नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्काय च पशुपते च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्ध्रे च गणीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय नमः शिवाय शिवतराय नमस्तीत्याय च कौल्याय नमः पार्याय च वार्याय च नमः प्रकरणाय चोत्तरणाय महातार्याय च लाद्याय नमः सत्याय च नमस्य गत्याय प्रभाख्याय च नमयिरिण्याय च प्रपद्याय च नमः शिलाय च क्षयनाय च नमः कबर्दिने च बलसे च नमो गोष्ठ्याय च गृह्याय च नमः सल्प्याय च गेह्याय च नमः काट्याय च गक्वरेशाय च नमो कदय्याय च निवेश्याय च नमः पागुन्दव्याय च रजस्याय च नमः सुख्याय च हरिद्याय च नमो लोभ्याय च लभ्याय च नमः शून्याय च नमः पर्ण्याय च वर्णसद्याय च नमोपक्रमाणाय चाभिघ्नते च नमः आज्ञिदते च प्रज्ञिदते च नमो वक्रिकेभ्यो देवानागुम्रयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसद्पदे दरिद्रन्नीललोकिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्जनामुदे या ते रुद्रशिवा तनु शिवा विश्वाकवेशति शिवा रुद्रस्य वेक्षीतया नो मृडजीवसे इमागं रुद्राय तपते कपतिने शेद्वीराय प्रपरामगे मतिं यथा नस्समदद्विपदे चतुष्पदे विश्वम्भुष्टङ्ग्रामे अस्मिन्ननादुरां मृडानो रुद्रोदनो मयस्य दीक्षयद्वीराय नमसा विदेमते यश्चन्द्रयोस्तमदिवायके पिता तस्यां रुद्रप्रणीतौ मानो महान्तमतमानोऽद्भगं मानमुख्यन्तमतमानमुख्यितं मानोवती पितरं मोतमातरं प्रियामानस्तनुगोत्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषमानो अश्वे शरीर्षः वीरान् मानो रुद्रवामितोपदीर्घ विश्वन्तो नमसा विदेमते आरात्ते गोक्तौतपूर्षग्ने शयद्वीराय सुम्नमस्ते ते अस्तु रक्षाजनो अधिदेव ब्रूतिदाय शर्म यच्छतु दश युवानं मृगन्नभीमवत्वमुग्रां मुडाचरित्रे रुद्रस्तवानो हन्यन्ते अस्मन्यो बन्धुसेनाः परिणो रुद्रस्य हेतर्वणक्तु परिद्वेषस्य दुर्मतिरगायोः अवस्थिरामगवद्भ्यस्तनुषमीड्ढस्तोकायतनयाय मुडयां मेडुष्टमशिवतमशिवो न सुमनाभवां परमे वृक्षायुधन्निदाय गृद्धिं वदामादरपिनागं बिभ्रदागगिं विकीर्त विलोकित नमस्ते अस्तु भगवः यास्ते सहस्रगं एतयोऽन्यमस्मन्यो बन्धुदाः सहस्राणि सहस्रदा बाहुवो समयेतयः तासामीशानो भगवः पराचीनामुखाकृतिं सहस्राणि सहस्रजो ये रुद्रामति भूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसे अस्मिन् महत्यन्नवे एन्दरिक्षे भवादे नीलग्रीवाश्यतिकण्ठा शर्वादः क्षमा च नीलग्रीवाश्यतिकण्ठादिभगं रुद्रा उपश्रुताः ये वृक्षेषु तत्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विश्गाचग्गपर्दिनः ये अन्येषु विद्यन्ते पात्रेषु पदो जनान् ये पदाम्बतिरिक्षैलवृताय व्युधा ये तीर्थानि प्रचरन्ति श्रीगावन्तो निशङ्गिनः ये एतावन्तस्य भूयागं दशजो रुद्राभिदस्तिरे तेषागं सहस्रयोजने वदन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे दिव्ये शामन्नं वादो वर्षम् एभ्यो दश प्राचे दश दक्षिणा दश प्रतीचे दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं दिष्णो यत्त्वनोद्वेष्टितं भोजब्बे ददामि त्र्यम्बकयजामगे दिगन्तिं पुष्टिवर्धनम् उर्वारुकं बन्धनां मृत्योर्मुक्षीयमामृतात् रुद्रो अग्नव्यो अब्जियवोषधीश्यो रुद्रो विश्वाभुवना विवेद तस्मै रुद्राय नमोऽस्तु तमुश्रयीदस्सु तन्वायो विश्वक्षक्षेदवेदस्यां
यश्वा एसौ मनसाय रुद्धन्नमो मृद्देरुमसरन्दुवस्य अयं मे अस्तो भगवान् अयं मे भगवत्तर अयं मे विश्ववे जगोऽयं शिवाभिमर्शनः एते सकस्यमयदम्बा च मर्त्यो मत्याय हन्तवे तालिक्तस्य मायया सर्वदया मे मृत्यवे स्वाहा मृत्यवे स्वाहा ओम नमो भगवते रुद्राय तमे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णु सदोदसेमावर्तन्तु वाङ्गिरा धूम्नैर्वाजे विरागदं वादच्च मे प्रथवच्च मे प्रियदिश्च मे प्रदिश्च मे गीतिश्च मे कृदुश्च मे स्वरश्च मे श्लोकश्च मे शावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुरश्च मे प्राणश्च मे पानश्च मे ध्यानश्च मे दत्त चित्तं च मादेतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मोजश्च मे सहश्च मे आयुश्च मे जरायुः आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे गाण च मे स्थान परोगम च मे शरीराण च मे चंत महादिवत्तं च मे मन्नश्च मे भामश्च मे मश्च मे वस्त धेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वश्मा च मे द्रागुया च मे विष्णं च मे विद्युच्च मे सक्तं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुगतं च मे विद्यं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुबतं च मरुद्धं च मरुद्धश्च क्लिप्तं च मे क्लिप्तश्च मे मतिश्च मे सुमतश्च मे शञ्च मे मयच्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे पद्मं च मे श्रेयश्च मे वत्सश्च मे असश्च मे भगच्च मे द्रविणं च मे अन्ता च मे दर्ता च मे क्षेमश्च मे दृढश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातं च मे सोच मे परोच मे शरीरं च मे लयश्च मरुतं च मे मृतं च मे नामेश्च मे जीवातुश्च मे दीर्घायुक्तं च मे नमित्तं च मे भयं च मे सुखं च मे शयनं च मे शूषा च मे सुदिनं च मे ओक्ष मे शून्यता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सवेदश्च मे श्रेष्ठ मे वृश्चिश्च मे जयत्तं च मोद्धृतं रैश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च विभुत मे प्रभु च मे पूयश्च मे पूर्णं च मे पूर्णतरं च मे कृतिश्च मे कुयवाश्च मे नं च मे सत् प्रियश्च मे वाश्च मे माशाश्च मे तिलात् मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च प्रियङ्गवश्च मे लवश्च मे श्यामाकाश्च मे नीवालाश्च अस्माच मे मृत्तिका च मे प्रियश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे तपश्च मे शामञ्च मे लोहञ्च मे क्लिष्टमापश्च मे विरुदश्च मोषश्च कृष्णवत्तं च मे कृष्णवत्तं च मे ग्राम्याश्च मे पशुवारण्याश्च यज्ञेन कल्पन्ते वृत्तं च मे वृत्तश्च मे भूतं च मे भूतिश्च मे वसुश्च मे वसतिश्च कर्म च मे शक्तिश्च मे तश्च मे एमश्च मे तिश्च मे गतिश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च पूषा च मे इन्द्रश्च मे बृहस्पति च मे इन्द्रश्च इत्तश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च तश्चा च मे इन्द्रश्च मे दाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च शिनो च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च विश्वे च मे देवा इन्द्रश्च मे पृथिवे च मे इन्द्रश्च अंतरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे तेजश्च मे इन्द्रश्च मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगंसश्च मे रश्मिश्च मे दाभश्च मे दिवविष्णुपागंसश्च अंतर्यामश्च मे इन्द्रायश्च मे मैत्रारुणश्च अश्विनश्च प्रतिपश्चानश्च मे शुक्रश्च मे मन्त्री च माकृणश्च वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे शुक्राश्च दिक्राख्याश्च मे द्राग्नश्च मे वैश्वदेवश्च मरुत्पतियाश्च मे मायेन्द्रश्च मादित्यश्च मे सावित्रश्च सारस्वतश्च मे पौष्णश्च मे पात्ने वतश्च मे आर्योजनश्च मे इष्ट मे वेदिष्ट मे दृश्याश्च मे सुरश्च मे चमदाश्च मे ग्रावाणश्च मे स्वरविष्णु पूर्वा दिशवने च मे द्रोणश्च मे वायुव्यान् च मे भूतवृत्तमाधवनिश्च माग्नेन्द्रं च मे अवृद्धान्
गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पददाश्च मे भृतश्च मे सुगाकारश्च मे अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च पृथ्वीश्च मे ददश्च मे द्वाश्च मे शक्रुरीरङ्कुरयोधश्च यज्ञेन कल्पन्तामिच्च मे सामज मे सोमश्च मे दुश्च दीक्षा च मे तपश्च मरुतं च मे वृतं च मे होरात्रयो वृष्याभृगन्तदन्तरे यज्ञेन कल्पेताम् गर्भाच्च मे वत्साश्च मे दैश्च मे दैवीश्च मे दत्यवार्थ पंचाविश्च मे पंजावेश्च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुर्यवाच्च मे तुर्यो पष्टवाच मे पष्टोयेच मोक्षाच मे वशाच मे ऋषवंच मे वेगंच मे नट्वाच मे देलुच्च आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मा यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां एकाच मे तस्य मे पंच च मे सप्त च मे नव एकादश च मे त्रयोदश च मे सप्तदश च मे नवदश च मे एकविगं ददेश्च मे त्रयोविगं ददेश्च पंचविगं ददेश्च मे सप्तविगं ददेश्च मे नवविगं ददेश्च एकत्रिगं दच्च मे त्रयत्रिगं दच्च मे चतुर्दश मे षोडश मे द्वादश मे षोडश मे विगं मे चतुर्विगं ददेश्च मे षाविगं ददेश्च मे द्वात्रिगं दच्च षट्त्रिगं दच्च मे चत्वारिगं दच्च मे चतुश्चत्वारिगं चत्वारिगं दत्त वाजश्च प्रथमश्च प्रियश्च कदश्च सुवश्च मूर्धा च वश्चेश्चान्तश्च भवनश्च पूर्णश्चाधिपतिश्च देवहार्मणो यज्ञनेर्बृहस्पतिरुग्धा मदानि सगं विश्वे देवासोक्तवाच मधुमनिष्ये मधुजनिष्ये मधु वक्ष्यामि मधु देवेभ्यो वाचमुद्गादुशोषेण्यां मनुष्येभ्यस्तम्मा देवा भवन्तु शोभायै विधरोनुमन्तु ओम शांति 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 प्रयच्छन्तु सौख्यं शुद्धस्पङ्गाशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे शीर्षा पुरुषा सहस्राक्ष सहस्रपाद तवोमिं विश्वतो वृत्वा अत्यतिष्ठतशाङ्कुलं पुरुष एवेदकं सर्वं यद्बोधयच्च भव्यम् उतामृतत्वशेषाणः अन्नेनातिलोकते तावानस्य महिमा अतो जायगश्च पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्धोदय पुरुषः पादोस्येहाभवात् पुनः ततो विश्वं व्यक्रामते शासनान्नशने अभे तस्मात् विराड जायत विराजो पुरुषः स जातोऽत्यच्युत पश्चात् भूमिमतो पुरः पुरुषेण अभिषा यज्ञमदन्वद सन्दोस्य सीताज ग्रीष्म शरद्दभिः सप्तसमिदक्षाः देवायज्ञं तन्वानाः अभग्नन् पुरुषं पशुं तयज्ञं वरक्षे प्रोक्षन् पुरुषं जातमकृतः तेन देवायन्त साध्यार्षयच्छे तस्मात् यज्ञा सर्वतः सम्प्रदं पृषदाज्यं पशुगुच्चागुचक्रे वायव्यान् आर्यान् ग्राम्याचे तस्मात् यज्ञा सर्वभूता सामान्यचक्रे
छन्दोगं च जग्रे तस्मात् तस्मात् जायत तस्मादश्वा जायन्त एके जो गावो जग्रे तस्मात् यत्पुरुषं व्यदधो कथिदा विकल्पयन् मुखं किमस्तको बाहो ओरोपाद उच्यते ब्राह्मणो समुखमादेते बाहो राजन्नकृता ओरोदस्य पद्यागशूद्रो जायते चंद्रमामनसो जातः चक्षो शौर्यो जायते मुखादिन्दश्चाग्निश प्राणाद्वायुर्जायत नाप्यादन्तरिक्षं श्रेष्ठो समवल्कत पद्भ्यां भौमेति स्तोत्रात् तथा लोकागम कल्पयन् वेदाः वेदं पुरुषं महान्तम् आदित्यवर्णन्तमदस्तवारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विदधन्यदास्ते दाता पुरस्ताद्यमुदा जहार शक्रपवेद्वान् परिदच्च तत्र तमेवं विद्वान् नमत योते नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते घनाकं मयमानसन्ते यत्तपूर्वे साध्यासन्ति देवाः अद्भक्सम्भूत पृथिव्यैरसा च विश्वकर्मणा समवर्ततादे तस्यत्यष्टा विदधोपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णन्तमसः परस्ताद् तमेवं विद्वानमतयोते नान्यपन्था विद्यते नाय प्रजापतिश्चिदगर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यातमते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणजनयन्तः देवा अग्रे तद्ब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे रेष्यते लक्ष्मे च पत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तः इष्टं मणिजानाम् अमुं मणिजानां सर्वं मणिजानाम् गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु वेशतं शन्नोऽस्तुद्धिपते शञ्चतुष्पदे ॐ शान्तिः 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 सुनवाम सोममराति यतो निदगाति वेदः अपरिषद दुर्गाणि विश्वानावे वदन्तं दुरितात् अग्निः तामग्निवर्णातवसाजल वैरोचने कर्मबले सुजुष्टा दुर्गां देवीगुं शरणं वंशे सुतरसरसे नमः अग्ने त्वां पारयानव्यो अस्मान् स्वस्ति दुर्गाणि विश्वा पोषवित्वे बहुलान वर्वे भवात्तोकाय तनयाय शय्यो विश्वाणो दुर्गः जात वेद सिन्धुन्ननावा दुरितादिवर्षे अग्ने अत्रवन्मनसा गृणानोऽस्माकं बोधविता तनूना प्रीतनादितं समानमुग्रं सदस्तात् तनःपररुग्गान् विश्वाक्षामद्देवोऽतिदुरितात् अग्निः यो अत्परे सना चवो तानभ्यसते स्वाञ्चाग्ने तनुवं पिप्रे स्वास्मभ्यं ततो भगमाय गोपे जुष्टमय जो निषिक्तं तवेन्द्र विष्णोरण संचरेम नागस्य पुष्टमभि सम्पदानो वैष्णवे लोके कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् नाम अरुणेन सुमनदसरा चंद्रामिरण्मय लक्ष्मी जातवेदो महावः तां महावः जातवेदो लक्ष्मी मलपगामिने यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणम् अश्वपूर्वामृतमध्यामस्तिनाद प्रबोधवे यं देवीं पक्वये श्रेर्मा देवेन्दुषदा
आं शोष्मितामिरण्यप्राकारामार्द्राञ्जलन्ति दीप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामयोपक्वे श्रियं चन्द्रां प्रभासाम् एषाञ्जलन्ते श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमें शरणमम्रवद्ये लक्ष्मीर्मे नश्यतां त्वामुर्णे आदित्यवर्णे तपदोति जातो विक्षोतबिल्वः तत्सबलानि सबलानन्तु मायान्तराय तवाक्य लक्ष्मेः उभयतमां देवदगकेते शमनासः अदर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुक्तिं ददातु मे क्षुत्पिपासामलाज्येष्ठामलक्षेणाशयामि निर्वाणमेघादे गन्धद्वारादुरादशान् तवष्टाङ्कलेशने ईश्वरे गन्धर्वभूतानां तामयोपक्वेषु यं मनसः कामाभूतिं वाचः सत्तमसेमहे उनां रूपमन्यस्तमये श्रेषयतां कर्दमेन प्रजाभूतामयि सम्भव कर्दमा वासय मे कुले मातरं पद्ममाने आपस्सदिग्धानि चिक्लितवत मे गृहे तदेवे
महतो महीयानात्मा गुहायान्निहितोऽस्य जन्तोः तमक्रतुं पश्यति वीतशोको धातुप्रसादान् महिमानमीशं सप्त प्राणा प्रभवन्ति